नक्षत्रसूक्तम्। नक्षत्रं कृत्तिका देवता अग्निः। ओम अग्निर्नः पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विंचक्षणं हविरासं जुहोतन यस्य भान्ति रश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा स कृत्तिकाभिरभिसंवत्सानः अग्निर्नो देवसुविते ददातु। नक्षत्रं रोहिणी देवता प्रजापतिः। प्रजापते रोहिणी वेतुपत्नी विश्वरूपा बृहती चित्रभानुः स नो यज्ञस्य सुविते ददातु यथा जीवेम शरदस्म वीराः। रोहिणी देव्युत गात् पुरस्तात् विश्वां रूपाणिं प्रतिमोदमाना प्रजापतिङ्गं हविषां वर्धयन्ति प्रिया देवानामुपयातु यज्ञं। नक्षत्र मृगशीर्षं देवता सोमः। सोमो राजा मृगशीर्षेण अग्नं शिवं नक्षत्रं प्रियमस्य धामम् आप्यायमानो बहुधा जनेषु रेतः प्रजां यञ्जमने ददातु यत्ते नक्षत्रं मृगशीर्षमस्ति प्रियगं राजन् प्रियतमं प्रियाणं तस्मै ते सोमहुविषा विधेम शन्न येदि द्विपदे शञ्चतुष्पदे। नक्षत्रम् आर्धा देवता रुद्रः। आर्धाया रुद्रः प्रथमानयेति श्रेष्ठो देवानां प्रतिरग्नीयानां नक्षत्रमस्य हविषा विधेम मानः प्रजाङ्गं रीरिषन्मोत्तवीरान् हेति रुद्रस्य परिणो वृणक्तु। आर्धा नक्षत्रं जुषतागं हविर्नः प्रमुञ्चमानो दुरितानि विश्वा अपागशगं सन्नु दतामराथिं। नक्षत्रं पुनर्वसु देवता अदितिः। पुनर्नो देव्यदिति स्पृणोतु पुनर्वसुः नः पुनरेता यज्ञं। पुनर्नो देवा अभियतु सर्वे पुनः पुनर्वो हविषा यजामः एवान देव्य दितिरनवर्वा विश्वस्य भर्त्री जगतः प्रतिष्ठा पुनर्वसु हविषां वर्धयन्ति प्रियं देवानामप्येतु पातः। नक्षत्रं पुष्यः देवता बृहस्पतिः। बृहस्पतिः प्रथमं जायमानः तिष्यं नक्षत्रमपि सम्बभूव श्रेष्ठो देवानां पृतनासु जिष्णुः दिशोनु सर्वा अभयन्नो अस्तु। तिष्यः पुरस्तादुत मध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् बाधे तां द्वेषो अभयं कृणुतां सुवीर्यस्य पतयस्याम। नक्षत्रम् आशेषं देवता सर्पाः। इदगं सर्पेभ्यो हविरस्तु जुष्टम् आश्लेषा येषा मनयन्ति चेतः ये अन्तरिक्षं पृथ्वीं क्षियन्ति तेन सर्पासो हवमागमिष्टाः। ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवी मानुसञ्चरन्ति येषामाश्लेषा अनयन्ति कामं तेभ्य सर्पेभ्यो मज्जुहोमि। नक्षत्रं मगा देवता पितरः। उपहूताः पितरो ये मदांसु मनोजवस सकृतं सुकृत्याः तेनो नक्षत्रे हवमागमिष्टा स्वबाधिर्यज्ञं प्रयतं जुषन्तां ये अग्निदग्धा येनग्निदग्धाः ये मुल्लोकं पितरः क्षियन्ति यागश्च विद्वागं च न प्रविज्ञ मंगासु यज्ञं सुकृतं जुषन्तां। नक्षत्रं पूर्वफल्गुनी देवता अर्यमा। गवां पतिः फल्गुनी नामसि त्वं तदर्यमन्वरुणमित्रचारु तं त्वां वयगं सनितारग सनीनां जीवा जीवन्तमपुसं विषेम येनेमा विश्वाभुवनानि सञ्जिता यस्य देवा अनुसंयन्ति चेतः। अर्यमा राजा जरस्तु विश्वान् फल्गुनीनां वृषभो रोरवीति। नक्षत्रम् उत्तरफल्गुनी देवता भगः। श्रेष्ठो देवानां भगवो भगासि तत्वा विदुः फल्गुनी स्तस्य वित्तात् अस्मभ्यं छत्रमजरक् सुवीर्यं गोमदश्व वपुदा वदुपसन्नुदेह भगोह दाता भग ईत्प्रदाता भगो देवी हि फल्गुनी राविवेश भगस्येत्तं प्रसवं गमेम यत्र देवैर्स्तदमादमदेमं। नक्षत्रहस्तः देवता सविता। आयातु देव सवितोपयातु हिरण्ययेन सुवृतारतेन वहन हस्तगं सुभगं विश्वनापसं प्रयच्छतं पपुरिं पुण्यमच्च हस्तः प्रयच्छ त्वमृतं वसीयः दक्षिणेन प्रतिगृह्णीम येनत् दातारं मध्य सविता विधेय योनो हस्ताय प्रसुवाति यज्ञं। नक्षत्रं चित्रा देवता त्वष्टा। त्वष्टा नक्षत्रमभ्येति चित्रां सुभगं ससंयुवतिगं रोचमानां निवेशयं नमृता न त्यागश्च रूपाणिं
पिगंशन भुवनानि विश्वा तन्नस्त्वष्टा तदुचित्रा विचष्टां तन्नक्षत्रं भूरिदा अस्तु मह्यं तन्नः प्रजां वीरवतीगं सनोतु गोभिर्नो अश्वैर्समनं मुक्तयज्ञं नक्षत्रं स्वाति देवता वायुः वायुर्नक्षत्रमभ्येति निष्पां तिग्मशृगो वृषभो रोरुवाणः समीरयन् भुवना मातरिश्वा अपद्वेषागंसि नुदता मरातिः तन्नो वायुस्तदु निष्पां शृणोतु तन्नक्षत्रं भूरिदा अस्तु मह्यं तन्नो देवासो अनुजानन्तु कामं यथा तरेम दुरितानि विश्वा नक्षत्रं विशाखा देवता इन्द्रागी दूरमस्मच्छत्रवो यन्तु भीताः तदिद्रागे कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञं पश्चात् पुरस्ता दभयन्नो अस्तु नक्षत्राणा मदिपत्नी विशाखे श्रेष्ठा मिन्द्रागी भुवनस्य गोपौ विषूच शूत्रणपबाधमानौ अपुच्छदं नुदतामरातिं पौर्णमासी पूर्णा पश्चादुत पूर्णा पुरस्तात् उन्मद्यथ पौर्णमासी जिगाय तस्यां देवा आदि संवसतः उत्तमेनाकम् इह मादयन्तां पृथ्वीं सुवर्चा युवती सुजोषां पौर्णमास्योऽङ्गा क्षोभमाना आप्याययतीं दुरितानि विश्वा उरुं दुहां यञ्जमानाय यज्ञं नक्षत्रमनुराधा देवता मित्रः रुद्धास्मं हव्यैर्नमसोपसद्यं मित्रं देवं मित्रदेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगा तु पुरस्तात् अनुराधा स इति यद्वदन्ति तन्मित्र एति प्रतिभिर्देवयानैः हिरण्ययै विततैः रन्तरिक्षे नक्षत्रं ज्येष्ठा देवता इन्द्रः इन्द्रो ज्येष्ठा मनुनक्षत्रमेति यस्मिन् वृत्रं तुर्येततारं तस्मिन् वयममृतं दुहानाः क्षुधतरेम दुरतिं दुरिष्टं पुरन्दराय वृषभाय दुष्णवे अपाडाय संहमानाय मीडुषे इन्द्राय ज्येष्ठा मधुहाना ऊरुं कृणोतु यजमानाय लोकं नक्षत्रं मूलं देवता प्रजापतिः मूलं प्रजां वीरवतीं विधेय पराक्षेतु निररुतिः पराचा गोपिनक्षत्रं पशुभिस्मक्तम् अहं भूर्याद्यञ्जमानाय मह्यम् अहर्नो अद्य सौविते ददातु मूलं नक्षत्रमिति यद्वदन्ति पराची वाञ्छातिरधृतिं मृदामि शिवं प्रजायै शिवमस्तु मह्यं नक्षत्रं पूर्वाषाढा देवता आपः य दिव्या आपः पयसा सम्बभूवुः या अन्तरिक्ष उत पार्थिवीर्याः यासामषाढा अनुयन्ति कामं तान आपः षट्स्योना भवन्तु याश्च कूप्या याञ्च नाद्या समुद्र्याः याश्च वैशन्तीरुत पांसचीर्याः यासामषाढा मधुभक्षयन्ति तान आपः षट्स्योना भवन्तु नक्षत्रम् उत्तराषाढा देवता विश्वदेवः तन्नो विश्वे उपं शृण्वन्तु देवाः तदषाढा अभिसंयतु यज्ञं न तन्नक्षत्रं प्रततां पशुभ्यः कृष्टिवृष्टियजमानाय कल्पतां शुभ्राः कन्यां युवतयं सुपेशसः कर्मकृतं सुकृतो वीर्यावतीः विश्वान् देवान् हविषां वर्धयन्तीः आषाढा काममुपयान्तु यज्ञं नक्षत्रम् अभिजित् देवता ब्रह्मा यस्मिन् ब्रह्म्याजयत सर्वमेतत् अमुञ्च लोकमिदमूच सर्वं तन्नो नक्षत्रमभिजिद्विजित्यं श्रियं ददात्व हृणीयमानम् उभौ लोकौ ब्रह्मणा सञ्जितेमौ तन्नो नक्षत्रमभिजिद्विचष्टां तस्मिन् वयं पृतना सञ्जयेम तन्नो देवासो अनुजानन्तु कामं नक्षत्रं श्रवणं देवता विष्णुः शृण्वन्ति श्रोणामृतस्य गोपां पुण्यामस्या उपं शृणोमि वाचं महीं देवीं विष्णुपत्रीं मजूर्यां प्रतीचीं मेनाङ्गहविषां यजामः त्रेधा विष्णुं रुरुगायो विचक्रमे महीं दिवं पृथ्वीं मन्तरिक्षं तच्छृणुनैति श्रव इच्छमाना पुण्यश्लोकं यञ्जमानाय कृण्वति नक्षत्रं श्रविष्ठा देवता वसवः अष्टो देवा वसवसोऽभ्ययासः चतस्रो देवी रजराः श्रविष्ठाः ते यज्ञं पातु रजसः पुरस्तात् संवत्सरीणं ममृतं स्वस्ति यज्ञं नः पातु वसवः पुरस्तात् दक्षिणन्तो वियन्तु श्रविष्ठाः पुण्यनक्षत्रमभि संविशाम मानो अराति
रगशगं सागन्नं नक्षत्रं शतभिषक् देवता वर्णः क्षत्रस्य राजा वर्णोऽधिराजः नक्षत्रानागं शतभिषग वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायः शतकं सहस्रां भेषजानीं दत्तः यज्ञन्नो राजा वर्णम् उपयातु तन्नो विश्वे अभिसंयतु देवाः तन्नो नक्षत्रगं शतभिषग जुषाणां दीर्घमायुः प्रतिरद्वेषजानीं नक्षत्रं पूर्वप्रोष्ठपदा देवता अज एकपादः अज एकपा दुदगात् पुरस्तात् विश्वां भूतानि प्रतिमोदमानः तस्य देवाः प्रसवं यति सर्वे प्रोष्ठपदासो अमृतस्य गोपाः विभ्राजमान स्तमिदान उग्रः आन्तरिक्ष मरुहद त्यक्तां तगं सूर्यं देवमजमेकपादं प्रोष्ठपदासो अनयन्ति सर्वे नक्षत्रम् उत्तरप्रोष्ठपदा देवता अहिर्बुद्भ्यः प्रथमानयेति श्रेष्ठो देवानामृत मानुषाणां तं ब्राह्मणा सोमपा सोऽभ्यासः प्रोष्ठपदासो अभिरक्षन्ति सर्वे चत्वार एकमपि कर्मदेवाः प्रोष्ठपदास इति यान् वदति ते बुद्धनियं परिषद्यङ्गं स्तुवन्तः अहिगं रक्षन्ति नमसोपसद्यं नक्षत्रं रेवती देवता पूषा रेवत्यन्वेति पन्तां पृष्टिपतिं पशुभा वाजबस्थ्यौ इमानि हव्या प्रयता जुषाना सुगेर्नो यानैरुपयातां यज्ञं क्षुद्रान् पशून् रक्षतु रेवती नः गावो नो अश्वागम् अन्वेतु पुरुषा अन्नगं रक्षतो बहुधा विरूपं वाजगं सानुतां यजमानाय यज्ञं नक्षत्रम् अश्विनी देवता अश्विनी देव तदश्विनां वश्वयुजो पयातां शुभं गमिष्टौ सुयमेभिरश्वैः स्वन्नक्षत्रगं हविषा यजं तौ मद्दा सम्पृक्तौ यजुषा समक्तौ यौ देवानां भिषजौ हव्यवाहो विश्वस्य दूता अमृतस्य गोपौ तौ नक्षत्रं जुजुषानो पयातां नमोऽश्विभ्यां कृणुमो श्रुभ्यां नक्षत्रम् अपभरणी देवता यमः अपपाप्मानं भरणीर्भरतुं तद्यमो राजा भगवान् विचष्टां लोकस्य राजा महतो महान् हि सुगन्नः पन्थामभयं कृणोतु यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्नेन मभ्यषिञ्चतं देवाः तदस्य चित्रकं हविषा यजामा अपं पाप्मानं भरणीर्भरतुम् अमावासी निवेशनी संगमनी वसूनां विश्वां रूपाणि वसून्या वेशयन्ति सहस्रपोषकं सुभगा रराणासन आगन वर्चसा संविधाना यत्ते देवा अददुर्भागधेय ममावास्ये संवसन्तो महित्वा सा नो यज्ञं प्रिपुहि विश्ववारे रयिन्नो देहि सुभगे सुवीरम् ओम शांति शांति शांति।